शिवो महेश्वरः शंभु पिनाकी शशि शेखरः वामदेवो विरूपाक्षः कपरदीनीललोहितः शंकरशूलपाणिश्च खट्वांगी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकंठो भक्तवत्सलः भवस्सर्वस्त्रिलोकेशः शितिकंठः शिवाप्रियः उग्रः कपाली कामारी रंधकासुरसूदनः गंगाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलाशवासी कवची कठोरः त्रिपुरांतकः वृषांको वृषभारूढो भस्मोद्धूलित विग्रहः सामप्रियः स्वरमयः त्रैमूर्तिरनीश्वरः सर्वज्ञ परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो प्राणनाथ प्रजापतिः हिरण्यरेता दुर्धर्षो गिरीशो गिरिशो नभः भुजङ्गभूषणो भर्गो गिरिधन्वा कृत्तिवासाः पुरा रातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशी महासेनः जनकश्चारुविक्रमः रुद्रो भूतपतिस्थाणुरहिर्भुज्ञो दिगंबरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्ध विग्रह शाश्वतः खंडपरशु रजः पाश विमोचन मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषदन्तभिदव्यग्रो दक्षाध्वरहरो Thank you.
अगनेत्रभिदव्यक्तः सहस्राक्षः सहस्रपाण अपवर्ग प्रदोनन्तस् तारकः परमेश्वरः अपवर्ग प्रदोनन्तस् तारकः परमेश्वरः अपवर्ग प्रदोनन्तस् तारकः परमेश्वरः।